महोदय। अस्तु अस्तु एतस्य काव्यस्य मङ्गलश्लोकेनैव आरम्भं करोमि। मङ्गलश्लोकाभ्याम् अस्तु। प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः। अस्तु तत्र गतकक्षायां 19 श्लोकाः अस्माभिः समापिताः। ततः परम् एका कथा आरभ्यते। कथा इति अत्र एवं सामान्यरूपेण कश्चित् पिता पुत्रम् उपदिशति, सः भागः अग्रे आरभ्यते। तत्र सः पिता पुत्रं बोधयति कुलविषये अथवा धनविषये विद्याविषये यः मदः भवति सः मदः व्यर्थः, तस्य किमपि मूल्यं नास्ति इत्येतत् बोधयति। पश्यामः। मथुरायामभूत् पूर्वं ब्राह्मणः श्रीमतां वरः यज्वाश्रुतनिधिर्नाम श्रुतिमान् विश्रुतश्रुतः। मथुरायाम् अभूत् पूर्वं ब्राह्मणः श्रीमतां वरः। पूर्वं मथुरायां, मथुरा इति तत्र उत्तरप्रदेशे इदानीम् उत्तरप्रदेशराज्ये विद्यमानं प्रसिद्धं स्थानं, श्रीकृष्णस्य स्थानं, जन्मस्थानं मथुरा। मथुरायां पूर्वं कश्चन ब्राह्मणः अभूत्, इत्युक्ते कश्चित् ब्राह्मणः आसीत्। श्रीमतां वरः, श्रीमन्तः ये सन्ति तेषु वरः इत्युक्ते श्रेष्ठः। श्रीमन्तः इत्युक्ते तत्र धनिकाः इत्यर्थे नास्ति, अत्र श्रीमन्तः इति योग्यता संपन्नः। तत्र श्रीः इति शब्दस्य सम्पत् इत्यर्थः। सम्पत् तत्र अनेकप्रकारिका भवितुमर्हति। विद्यासम्पत्, गुणसम्पत्, शीलसम्पत् इति एवं सम्पत् येन केनापि प्रकारेण भवितुमर्हति। तादृशी श्रीः यस्य अस्ति सः श्रीमान्। तेषां वरः इत्युक्ते तेषु श्रेष्ठः कश्चित् ब्राह्मणः पूर्वमासीत् मथुरायां। पुनः सः कीदृशः आसीत्? यज्वा। यज्वा इत्युक्ते यागादिकं सः कृतवान् आसीत्। यः यागं कृतवान् सः यज्वा इति। श्रुतनिधिर्नाम, श्रुतनिधिः इति सः ब्राह्मणः, तस्य नाम आसीत् श्रुतनिधिः इति। अत्र वयम् एतस्मिन् काव्ये पश्यामः चेत् नामान्यपि सार्थकानि नामानि भवन्ति। कदाचित् वयम् इतः एतादृशानि नामानि स्वीकर्तुमपि शक्नुमः। यस्य कस्यापि नामकरणीयं चेत् इतः वयं कदाचित् स्वीकर्तुमपि शक्नुमः। श्रुतनिधिः इति। श्रुतम् इत्युक्ते शास्त्रम् इति। शास्त्रस्य निधिः अथवा शास्त्राणां निधिः इत्युक्ते यः शास्त्रे निष्णातः अथवा यः शास्त्राणि अधीतवान् तादृशः भवति श्रुतनिधिः। एवञ्च श्रुतनिधिः नाम कश्चित् ब्राह्मणः आसीत्। पुनः श्रुतिमान्। श्रुतिः इति शब्दस्य वेदः इत्यर्थः। तर्हि श्रुतिमान् इत्युक्ते वेदवान्, तन्नाम वेदाध्ययनं यः कृतवान् तादृशः। विश्रुतश्रुतः। पुनः श्रुतनिधिः इति तस्य नाम उक्तम्, इदानीं विश्रुतश्रुतः इति तस्य विशेषणं। सः श्रुतनिधिः इति किमर्थं नाम प्राप्तवान् अथवा तस्य श्रुतनिधिः इति नाम कथं सार्थकम् इति चेत् सः विश्रुतश्रुतः आसीत्। तस्य श्रुतं विश्रुतम् आसीत्। अत्रापि पुनः श्रुतम् इत्युक्ते शास्त्रम् इति, विश्रुतम् इत्युक्ते प्रसिद्धम्। विश्रुतम् इत्यस्य प्रसिद्धम् इत्यर्थः। तर्हि यस्य शास्त्रं प्रसिद्धं तादृशः विश्रुतश्रुतः इत्युक्ते
तस्य शास्त्रं प्रसिद्धम् इत्यस्य कः अर्थः? तस्य शास्त्रज्ञानं प्रसिद्धम् इति। इत्युक्ते सः अतीव प्रख्यातः शास्त्रज्ञः आसीत्, अतीव प्रख्यातः विद्यावान् आसीत्। अत्र विग्रहवाक्यं तु विश्रुतं श्रुतं यस्य सः इति। श्रुतम् इत्यस्य शास्त्रम् इत्यर्थः, विश्रुतम् इत्यस्य प्रसिद्धम् इति। एवञ्च तादृशः कश्चित् ब्राह्मणः आसीत्। तस्य मुक्तालता नाम प्रांशुवंशसमुद्भवा बभूव वल्लभा पत्नी लावण्यललिताकृतिः। तस्य काचित् पत्नी आसीत् मुक्तालता नाम काचित् तस्य पत्नी आसीत्, मुक्तालता इति तस्याः नाम। सा कीदृशी? प्रांशुवंशसमुद्भवा, प्रांशुवंशे समुद्भवा इत्युक्ते प्रांशुवंशे समुत्पन्ना, प्रांशुवंशे जाता। प्रांशुः इत्यस्य उन्नतः इत्यर्थः, उन्नतः इत्यस्मिन् अर्थे प्रांशुः इति एषः शब्दः। एवञ्च प्रांशुवंशः इत्यस्य उन्नतः वंशः इत्यर्थः, इत्युक्ते उच्चकुलं, श्रेष्ठः वंशः इति। एवञ्च प्रांशुवंशे उन्नतवंशे समुद्भवा समुत्पन्ना काचित् मुक्तालता इति काचित् स्त्री, तस्य पत्नी आसीत् वल्लभा। वल्लभा इत्युक्ते तस्य प्रिया आसीत् इति। वल्लभः वल्लभा प्रियः प्रिया इत्यर्थः। लावण्यललिताकृतिः, लावण्यम् इत्युक्ते सौन्दर्यं। तेन तस्य सौन्दर्यकारणेन यस्याः आकृतिः ललिता आसीत् तादृशी लावण्यललिताकृतिः। इत्युक्ते तत्र आङ्ग्लभाषायां गुड् लुकिङ्ग् इति वदन्ति खलु, तादृशी लावण्यललिताकृतिः सा आसीत्। तस्यां तस्याभवत् कान्तः सुवृत्तः सगुणाग्रणीः पुत्रस्तेजो निधिर्नाम विद्याविमलदर्पणः। तस्यां तस्य अभवत् कान्तः सुवृत्तः सगुणाग्रणीः पुत्रः तेजोनिधिर्नाम। अत्र सगुणाग्रणीः इत्यत्र सुगुणाग्रणीः इत्यपि पाठान्तरमस्ति इति तत्र अधः दत्तवन्तः। सुगुणाग्रणीः इत्येव सम्यक् इति अहं चिन्तयामि। सगुणाग्रणीः इत्यपि भवितुमर्हति। अस्तु, उभयतापि तस्य अर्थः कः भवितुमर्हति इति पश्यामः। तस्याम् इत्युक्ते तस्यां मुक्तालतायां, तस्य इत्युक्ते श्रुतनिधिः इति यः तस्य ब्राह्मणस्य पुत्रः जातः। कीदृशः? कान्तः। कान्तः इत्युक्ते कान्तिमान् तेजोवान् इति। कान्तः कश्चित् पुत्रः जातः। सुवृत्तः, शोभनं वृत्तं यस्य सः सुवृत्तः इत्युक्ते यस्य चारित्र्यम् उत्तमम् अस्ति, शोभनम् अस्ति, तादृशः। वृत्तम् इत्युक्ते चारित्र्यं, व्यवहारः इति। यस्य व्यवहारः शोभनः, यस्य चारित्र्यं शोभनं, तादृशः सुवृत्तः। सुवृत्तः कश्चित् पुत्रः जातः। सगुणाग्रणीः, गुणैः सहिताः ये भवन्ति ते सगुणाः। तेषाम् अग्रणीः, अग्रणीः इत्युक्ते मुख्यः, प्रमुखः, अग्रेसरः इत्यर्थः। ये गुणवन्तः सन्ति, उत्तमगुणैः युक्ताः ये सन्ति, तेषाम् अग्रणीः, तेषां मुख्यः। तत्र अग्रणीः इति यः शब्दः अतीव विशिष्टः। विशिष्टः इत्युक्ते ईकारान्त पुंलिङ्गशब्दः एषः। सामान्यतः वयम् ईकारान्त स्त्रीलिङ्गशब्दान् जानीमः,
ईकारान्तशब्दाः अधिकतया स्त्रीलिङ्गे भवन्ति, ते एव प्रसिद्धाः वस्तुतः। ईकारान्तपुंलिङ्गशब्दाः अतीव विरलाः। केचन विशिष्टशब्दाः सन्ति, यथा सुधीः इति, सेनानीः इति, तथैव एषः अपि अग्रणीः इति शब्दः। अग्रे नयति इति अग्रणीः। प्रमुखः, मुख्यः अथवा अग्रेसरः इत्यर्थे एषः शब्दः। अग्रणीः, अग्रण्यौ, अग्रण्यः, अग्रण्यम्, अग्रण्यौ, अग्रण्यः, अग्रण्या, अग्रणीभ्याम्, अग्रणीभिः इत्येवं रीत्या एतस्य रूपाणि भवन्ति। एतादृशाः शब्दाः यदि द्रष्टव्याः, इत्युक्ते एतादृशानां शब्दानां रूपाणि यदि द्रष्टव्यानि, तर्हि अहं पुस्तकद्वयं वदामि, तत्र भवन्तः द्रष्टुं शक्नुवन्ति। एकं तु रूपचन्द्रिका इति एकं पुस्तकमस्ति, तत्र एतादृशानां बहूनां नामपदानां रूपाणि दत्तानि, विविधानां नामपदानां। विविधानि नामपदानि इत्युक्ते तत्र अकारान्ताः, इकारान्ताः, उकारान्ताः, सर्वविधैः वर्णैः ये अन्त्यं प्राप्नुवन्ति, तादृशानि प्रायः शताधिकविधानि पदानि तत्र दत्तानि, यत् नाम तेषां विभक्तिरूपाणि दत्तानि, तत्र द्रष्टुं शक्नुवन्ति। पुनः सुबन्तशेवधिः इत्यस्ति, तत्रापि एवं विविधानां शब्दानां रूपाणि दत्तानि। इत्युक्ते एतादृशानि विशिष्टपदानि यदि प्राप्यन्ते, तर्हि पुनः एतेषां विभक्तिरूपाण्यपि यदि ज्ञातव्यानि, तर्हि तत्र द्रष्टुं शक्यते। एवञ्च सगुणानाम् अग्रणीः, उत्तमगुणैः युक्तानां सज्जनानां ये गुणवन्तः सन्ति, तेषां मुख्यः सः आसीत्। इत्युक्ते एषोऽपि अतीव गुणवान् आसीत् इति। तस्य नाम आसीत् तेजोनिधिः इति। तत्र पूर्वं पितुः नाम यथा श्रुतनिधिः इति, तथा पुत्रस्य नाम अत्र तेजोनिधिः इति। तेजसां निधिः अथवा तेजसः निधिः। पिता विद्यावान्, पुत्रः तेजोवान्। एवञ्च तेजोनिधिर्नाम पुत्रः आसीत् विद्याविमलदर्पणः। विद्याविमलदर्पणः इत्युक्ते विद्यया विमलः दर्पणः इव। इत्युक्ते दर्पणः विमलः कदा भवति, यदा सः स्वच्छः भवति तदा। एषोऽपि तादृशः विमलदर्पणः इव आसीत्, किन्तु कया? विद्यया। विद्याकारणेन विमलदर्पणः इव आसीत्, अतः विद्याविमलदर्पणः इति। तादृशः कश्चित् तेजोनिधिः इति तस्य पुत्रः जातः। स धीमान् वेदविद्वादी कविः सर्वकलालयः, सभासु विदुषां चक्रे लज्जयावनतं शिरः। सः धीमान् वेदवित् वादी कविः सर्वकलाश्रयः। एवं बहुविधाः गुणाः तस्मिन् आसन्। धीमान् आसीत्, धीमान् इत्युक्ते बुद्धिमान्। वेदवित् आसीत् इत्युक्ते वेदान् वेत्ति स्म। वेदान् यः वेत्ति सः वेदवित्। अत्र वेदविद् इति दकारान्तं प्रातिपदिकं, वेदवित् वेदविदौ वेदविदः। प्रथमाविभक्तौ एकवचने वेदवित् इति तकारः भवति। एवञ्च वेदवित् वादी, वादी इत्युक्ते वादे निपुणः। कविः, सः कविरपि आसीत्। विद्वांसः सर्वेपि कवयः अपि भवन्ति इति नास्ति नियमः, किन्तु एषः विद्वान् अपि बुद्धिमान् अपि आसीत्, वेदवित् अपि आसीत्, कविः अपि आसीत्। सर्वकलाश्रयः, सर्वकलालयः, सर्वासामपि कलानाम् आलयः। इत्युक्ते न केवलम् एकां कलाम्, अपि तु बह्वीः कलाः सः जानाति स्म। बह्वीषु कलासु परिणतः आसीत्।
समर्थः आसीत्। नाम कवितारचना, सङ्गीतम् इत्यादिषु बहुषु कलासु तस्य नैपुण्यमासीत्। सर्वकलालयः। तादृशः सभासु विदुषां चक्रे लज्जया अवनतं शिरः। सः सभासु विदुषां शिरः लज्जया अवनतं चक्रे। तस्य पाण्डित्यं कीदृशम् आसीदिति चेत् सभासु विद्वत्सभासु अन्येषां विदुषां शिरः लज्जया अवनतं यथा स्यात् तथा कृतवान् इति। इत्युक्ते तेषाम् अपेक्षया अधिकं पाण्डित्यं सः प्रदर्शयति स्म। इत्युक्ते एतस्य पाण्डित्यं दृष्ट्वा अन्ये विद्वांसः शिरः अवनमयन्ति स्म, अथवा स्वयमेव तेषां शिरः अवनतं भवति स्म अन्येषां विदुषां। तथा पाण्डित्यम् एतस्य आसीत्। नाम एतस्य पुरतः अन्ये विद्वांसः लज्जाम् अनुभवन्ति स्म। एवञ्च एषः विदुषां शिरः अवनतं चक्रे अवनतं कृतवान्। विदुषां शिरः अवनतं यथा स्यात् तथा चक्रे तथा कृतवान्। चक्रे इति कुरुते इति यत् आत्मनेपदीरूपम् अस्ति, करोति इति परस्मैपदीरूपं, तस्यैव आत्मनेपदीरूपं कुरुते इति तस्य लिट्लकाररूपं। चक्रे चक्रे चक्राते चक्रिरे इति। लट्लकारे कुरुते कुर्वाते कुर्वते इति रूपाणि भवन्ति। लिट्लकारे चक्रे चक्राते चक्रिरे इति। एवं चक्रे इति लिट्लकारः, लिट्लकाररूपं कृतवान् इत्यर्थः। सन्दर्भदोषज्वरितं ग्रीवास्तम्भयुतं रहः प्रशमाय पिता स्नेहात् पथ्यं वक्तुं प्रचक्रमे। किन्तु यद्यपि सः उत्तमः, यद्यपि सः सुवृत्तः इति पूर्वमेव उक्तं, पुनः सगुणाग्रणीः अपि आसीत्, तथापि दर्पदोषज्वरितः आसीत् सः। दर्पः इति यः दोषः तेन दोषेण ज्वरितः। इत्युक्ते दर्पज्वरः तस्य आसीत् इति। दर्परूपः ज्वरः तस्य आसीत्। दर्परूपज्वरेण पीडितः आसीत्। ज्वरितः इत्युक्ते ज्वरः यस्य सञ्जातः सः ज्वरितः। एतस्य कः ज्वरः इत्युक्ते दर्पः एव एतस्य ज्वरः। दर्परूपः ज्वरः एतस्य सञ्जातः, अतः दर्पदोषज्वरितः एषः जातः। तं दर्पदोषज्वरितं पुनः ग्रीवास्तम्भयुतं। ग्रीवास्तम्भः इति एषः शब्दः पुनः पुनः अत्र अस्मिन् प्रसङ्गे आगच्छति। गतकक्षायाम् अहं एतस्य अर्थम् उक्तवान् आसं खलु। यदा कश्चित् अहङ्कारी भवति तदानीं तस्य ग्रीवा इत्युक्ते कण्ठः अतीव स्टिफ् भवति। स्तम्भः इत्युक्ते स्टिफ्नेस् इति। तस्य ग्रीवा स्तब्धा भवति, तस्य कण्ठः स्तब्धः भवति, अथवा कण्ठस्य स्तम्भः जायते। इत्युक्ते तस्य सः कदापि न अवनमति, तस्य शिरः कदापि अवनतं न भवति विनयेन इति तात्पर्यम्। अतः तस्यापि ग्रीवा स्तब्धा आसीत्। एवञ्च ग्रीवास्तम्भयुतं तं पुत्रं, यस्य ग्रीवायाः स्तम्भः यस्य जातः तादृशः ग्रीवास्तम्भयुतं तं पुत्रं रहः। रहः इत्युक्ते रहसि, एकान्ते। प्रशमाय पिता स्नेहात् पथ्यं वक्तुं प्रचक्रमे। तस्य प्रशमाय, तस्य दर्पस्य प्रशमाय, प्रशमः इत्युक्ते शमनम्, उपशमनं, निवारणं। तस्य दर्पस्य शमनाय, प्रशमाय पिता स्नेहात् पथ्यं वक्तुं प्रचक्रमे।
स्नेहवशात् पुत्रे तस्य या प्रीतिरासीत् तया प्रीत्या अथवा तेन स्नेहेन पथ्यं वक्तुं प्रचक्रमे। पथ्यम् इत्युक्ते हितम्। पथ्यमिति शब्दस्य वस्तुतः पथि योग्यम् इत्यर्थः। इत्युक्ते यत् मार्गे योग्यं भवति तत् इति। अत्र पथ्यम् इत्यस्य हितं, येन कस्यचित् हितं जायते तादृशं पथ्यं वक्तुं प्रचक्रमे, आरब्धवान्। प्रक्रमते इति क्रियापदस्य लिट्लकाररूपम् एतदपि। अत्र लिट्लकारस्य रूपाणि वयं बहूनि पश्यामः। प्राचीनकाव्येषु एतत् अत्यन्तं स्वाभाविकम्। तत्र परोक्षभूतकाले लिट्लकारस्य प्रयोगः सामान्यतः क्रियते। प्राचीनकाव्येषु वयं सर्वत्रापि पश्यामः। अत्रापि प्रक्रमते इति लट्लकाररूपं भवति। प्रक्रमते इत्युक्ते आरभते, आरम्भं करोति इति। तस्य लिट्लकाररूपं प्रचक्रमे, प्रचक्रमाते, प्रचक्रमिरे इति। एवञ्च हितवचनानि वक्तुम् आरब्धवान् पिता। किं वदति? पुत्रमिथ्याभिमानेन किं प्रयातोऽसि मूढतां यन्मदद्विरदारूढः पूज्य पूजासु लज्जसे। पुत्र इति तस्य संबोधनं कृत्वा वदति, मिथ्याभिमानेन किं मूढतां प्रयातोऽसि। मिथ्याभिमानेन, मिथ्याभिमानः इत्युक्ते वृथा अभिमानः। तेन वृथाभिमानेन, मिथ्याभिमानेन किं मूढतां प्रयातोऽसि, किं मूढतां प्राप्तवान्। प्रयातः इत्युक्ते प्रयाति, गच्छति इत्यर्थः। इत्युक्ते अत्र मूढतां प्रयाति इत्युक्ते मूढतां प्राप्नोति, मूढः भवति इत्यर्थः। किं भवान् मिथ्याभिमानेन मूढः सञ्जातः, मूढतां प्राप्तवान्? किमर्थं? यत् इत्युक्ते यतः। अहं किमर्थम् एवं वदामि इति चेत्, मदद्विरदारूढः पूज्य पूजासु लज्जसे। मदरूपः यः द्विरदः, तं द्विरदम् आरूढः भवान् पूज्य पूजासु लज्जसे। भवान् इदानीम् अथवा त्वम् इदानीं मदरूपं द्विरदम् आरूढवान् असि। द्विरदः इत्युक्ते गजः। मदरूपः यः गजः अस्ति, मदरूपः गजः अथवा मदगजः, मत्तः गजः इत्युक्ते मदेन युक्तः गजः। तादृशं गजम् आरूढः भवान्। एवम् आरुह्य पूज्यपूजासु लज्जसे। ये पूज्याः सन्ति तेषां पूजां भवान् न करोति। पूजा इत्युक्ते अत्र आदरः इति, सम्मानः, आदरः इत्युक्ते ये पूज्याः सन्ति, वस्तुतः ये पूजनीयाः सन्ति, तेषाम् आदरं भवान् न करोति। ये वस्तुतः आदरणीयाः सन्ति, सम्माननीयाः ये सन्ति, तेषां सम्मानं भवान् न करोति, तेषाम् आदरं भवान् न करोति। तत्र भवान् लज्जाम् अनुभवति। किमर्थं? मदकारणेन। पुत्रमिथ्याभिमानेन किं प्रयातोऽसि मूढतां यन्मदद्विरदारूढः पूज्य पूजासु लज्जसे। नास्त्युपायः स संसारे दर्पश्वभ्रनिपातिनां मूढानां क्रियते येन क्षणं हस्तावलम्बनम्। नास्त्युपायः सः संसारे दर्पश्वभ्रनिपातिनां मूढानां। दर्पश्वभ्रनिपातिनां मूढानां संसारे सः उपायः नास्ति। कः उपायः? येन क्षणं हस्तावलम्बनं, येन क्षणं हस्तावलम्बनं क्रियते। दर्पश्वभ्रनिपातिनः ये सन्ति मूढाः, दर्परूपं यत् श्वभ्रं,
शुभ्रम् इत्युक्ते रन्ध्रम् इत्यर्थः। दर्परूपं यत् रन्ध्रं तस्मिन् रन्ध्रे ये निपतिताः, तस्मिन् रन्ध्रे ये पतितवन्तः, दर्परूपे रन्ध्रे, दर्परूपे श्वभ्रे, दर्परूपे रन्ध्रे ये निपतिताः पतितवन्तः तेषां दर्पश्वभ्रनिपातिनां मूढानाम्। अत्र दर्पश्वभ्रनिपातिन् इति नकारान्तशब्दः। दर्पश्वभ्रे निपतति इति दर्पश्वभ्रनिपाती, तेषां दर्पश्वभ्रनिपातिनां, दर्पश्वभ्रनिपातिनां मूढानां कश्चन उपायः नास्ति येन क्षणं हस्तावलम्बनं क्रियते। तेषां क्षणकालमपि हस्तावलम्बनं कर्तुं, हस्तावलम्बनम् इत्युक्ते तत्र हस्तं गृहीत्वा तत्र तस्य आधारप्रदानम्, आश्रयप्रदानम् अथवा तस्य उद्धरणं, हस्तं गृहीत्वा तस्य उद्धरणं कर्तुं, तस्य उद्धारं कर्तुं कोऽपि उपायः नास्ति। क्षणकालमपि तस्य उद्धारः कर्तुं न शक्यते, क्षणकालमपि तस्य हस्तावलम्बनं कर्तुं न शक्नुमः। तादृशः कोऽपि उपायः संसारे नास्ति। इत्युक्ते मूढानाम् उद्धारः महते कष्टाय इति तात्पर्यम् एतस्य। एवं स्थिते कष्टं केनोपदिष्टस्ते विनष्टविनयस्मृतेः मदः साधुजनानिष्टः कुलविद्याधनोद्भवः। एवं स्थिते कष्टं तत्र कष्टः इत्यपि पाठान्तरमस्ति इति तत्र दत्तमस्ति। अतः कष्टः इति यदि उच्यते तर्हि मदः इत्यनेन सह वयं तत्र अन्वयं कर्तुं शक्नुमः। कष्टः इत्युक्ते अतीव क्लेशजनकः इति। कः मदः, तत्र अग्रिमः पङ्क्तौ मदः इत्यस्ति खलु, तेन सह अन्वयः। कष्टः इति स्वीकुर्मः चेत् तेन सह अन्वयः। केवलं कष्टम् इत्यस्ति चेत् इदं कष्टं यत् भवान् एवं मदेन गृहीतः अस्ति इत्येवमपि तात्पर्यं स्वीकर्तुं शक्नुमः। कष्टः इति वयं पुंलिङ्गे स्वीकुर्मः चेत् अग्रे मदः इत्यनेन सह अन्वयं कर्तुं शक्नुमः। ते इत्युक्ते तव, विनष्टविनयस्मृतेः तव अयं मदः केन उपदिष्टः? कः एतादृशं मदं भवन्तम् उपदिष्टवान्? कीदृशस्य भवतः? विनष्टविनयस्मृतेः। विनयस्य स्मृतिरेव भवतः विनष्टा। इत्युक्ते मया विनयशीलेन भाव्यम् इत्येषा स्मृतिरेव भवतः विनष्टा अस्ति। एवञ्च विनयस्मृतिः यस्य विनष्टा सः विनष्टविनयस्मृतिः। एवञ्च विनष्टविनयस्मृतेः तव एषः मदः केन उपदिष्टः? इत्युक्ते त्वाम् एतं मदं कः उपदिष्टवान्? कीदृशः मदः? कष्टः मदः। कष्टः इत्युक्ते क्लेशजनकः इति। पुनः सः मदः कीदृशः? साधुजनानिष्टः। साधुजनानाम् अनिष्टः इत्युक्ते साधुजनाः न इच्छन्ति एतादृशं मदम्। यादृशं मदं साधुजनाः न इच्छन्ति तादृशम् एतं मदं भवते कः उपदिष्टवान्? पुनः कुलविद्याधनोद्भवः। पुनः एषः मदः कथम् उत्पन्नः? केन कारणेन उत्पन्नः? कुलविद्याधनोद्भवः। कुलोद्भवः इत्युक्ते कुलकारणेन उत्पन्नः, विद्याकारणेन उत्पन्नः, धनकारणेन उत्पन्नः। एवञ्च कुलेन, विद्यया, धनेन वा उत्पन्नः। अत्र पञ्चम्याः प्रयोगः इतोपि समुचितः। कुलात्, विद्यायाः, धनाद्वा उत्पन्नः यः मदः, उद्भवः यः मदः, तादृशः मदः भवते केन उपदिष्टः?
अस्थिरः कुलसम्बन्धः सदा विद्याविवादिनी मदो मोहाय मिथ्यैव मुहूर्तनिधनं धनम्। इदानीम् एकैकस्यापि कुलस्य विद्यायाः धनस्य च एतेषां त्रयाणामपि के दोषाः भवन्ति इति वदति। अस्थिरः कुलसम्बन्धः, कुलसम्बन्धः अस्थिरः, एतद्विषये पूर्वं बहुभिः श्लोकैः तेन उक्तम्। तत्र कुले कश्चित् मूलपुरुषः भवति, तेन सह वास्तविकः सम्बन्धः सः नित्यः न भवति, अस्थिरः भवति। तत् यत्र कुत्रापि मध्ये विच्छिन्नः स्यात् सः सम्बन्धः, अतः कुलसम्बन्धः सर्वदापि अस्थिरः। सदा विद्याविवादिनी, अत्र विद्याविवादिनी इति पृथक् पृथक् पदमस्ति, अत्र किञ्चित् योजितमिव दृश्यते, किन्तु वस्तुतः विद्याविवादिनी भवति इत्युक्ते विद्याविवादं जनयति। विद्या सर्वदा विवादं जनयेत् इति नास्ति नियमः, किन्तु अविवेकेन युक्ता विद्या विवादं जनयति इति तात्पर्यं। तत् सः अग्रे विद्यामदः इत्यत्र वदति, विद्या कीदृशी भवेत् इत्यादि विषये विस्तरेण सः वदति। एवञ्च विद्या विवादिनी भवति इत्युक्ते विद्या सर्वदापि विवादं जनयति। मदः मोहाय मिथ्यैव मुहूर्तनिधनं धनम्। मदः मिथ्या एव भवति इत्युक्ते वृथा भवति, सः मोहाय भवति। मदः अस्मासु मोहं जनयति। मोहः इति शब्दस्य मूर्च्छा इत्यर्थः। इतोपि एकः अर्थः प्रज्ञाशून्यता इति मोहः इत्यस्य। तादृशीं प्रज्ञाशून्यतां जनयति मदः, अतः मदः मोहाय भवति। मदः मोहं जनयति, पुनः सः मिथ्या एव इत्युक्ते वृथा एव, निष्प्रयोजिका भवति। निष्प्रयोजिका न, निष्प्रयोजकः। मिथ्या इति एतद् अव्ययमस्ति, अत्र मिथ्या इति आकारान्तमस्ति इति एतत् स्त्रीलिङ्गरूपम् इति न चिन्तनीयम्, एतद् अव्ययमस्ति मिथ्या इति। अतः मदः मिथ्या इत्युक्ते मदः वृथा। पुनः धनं कीदृशम् इति चेत् मुहूर्तनिधनं धनम्। एकस्मिन् मुहूर्ते एव निधनं प्राप्नोति धनं। निधनम् इत्युक्ते नाशः इत्यर्थः। मरणम् इत्यस्मिन् अर्थे प्रयोगः क्रियते खलु, अत्र तथैव नाशः इत्यर्थे अत्र प्रयोगः। एवञ्च मुहूर्तनिधनं धनं, मुहूर्ते निधनं यस्य तत् मुहूर्तनिधनं। किं धनम् इत्युक्ते धनं क्षणेनैव नष्टं भवितुम् अर्हति। एवञ्च कुलसम्बन्धः अस्थिरः, विद्या विवादिनी भवति, मदः मोहाय भवति, धनं मुहूर्तनिधनं भवति इति त्रयाणामपि, त्रयाणां न चतुर्णामपि, इत्युक्ते एतैः त्रिभिः सह मदस्यापि हानिः का, तेन का हानिः जायते, कीदृशी हानिः जायते इति वर्णयति। अनन्तरम् एतदेव कुलीनत्वम् एतदेव गुणार्जनम् यत्सदैव सतां सत्सु विनयावनतं शिरः। एतदेव कुलीनत्वम्, तर्हि कुलीनत्वं नाम किम्? इदानीं पूर्वं किम् उक्तं? कुलसम्बन्धः अस्थिरः इति। तत्र किमपि कापि स्थिरता तत्र नास्ति इति। तर्हि वस्तुतः कुलीनत्वं नाम किम् इति चेत् अग्रे तद्वदति। अपि च एतदेव गुणार्जनं, वस्तुतः गुणार्जनं नाम किम् इति चेत् सदैव सत्सु विनयावनतं शिरः। अत्र सतां सत्सु इति शब्दद्वयं प्रयुक्तं। वस्तुतः सत् इति शब्दस्य षष्ठी विभक्तौ बहुवचने सताम् इति, सप्तम्यां बहुवचने सत्सु इति भवति। तत्र
पाठान्तरमपि किमपि न दर्शितम्, अतः वारद्वयम् अत्र किमर्थं प्रयुक्तम् इति किमपि तत्र तस्य औचित्यं किम् इति न जानामि। तात्पर्यं तु सत्सु इत्युक्ते सज्जनानां पुरतः विनयेन शिरः अवनतं चेत्, शिरः विनयावनतं चेत्, विनयेन शिरः अवनतं चेत् तदेव कुलीनत्वं, तदेव गुणार्जनम् इति। एतेन श्लोकेन विनयस्य महत्त्वं वदति। वास्तविकं कुलीनत्वं नाम विनयः, वास्तविकं गुणार्जनं नाम विनयः। कुत्र? सतां पुरतः। एतदेव कुलीनत्वम्, एतदेव गुणार्जनं, यत्सदैव सतां सत्सु विनयावनतं शिरः। अनन्तरं दयैव विदिता विद्या सत्यमेवाक्षयं धनम्, अकलङ्कविवेकानां शीलमेवामलं कुलम्। दया एव विदिता विद्या। तर्हि विदिता विद्या का? विदिता इत्युक्ते अत्र विख्याता इति, प्रसिद्धा इति। एतद् विदितम् इत्युक्ते एतद् ज्ञातम् इत्यर्थः यथा अस्ति तथैव एतत् प्रसिद्धमेव इति। एवञ्च विदिता विद्या इत्युक्ते प्रसिद्धा विद्या का इति चेत् दया एव। इदानीं पूर्वं तेन किमुक्तं? सर्वत्रापि इदानीं तत्र धनम् इति अस्ति, तत्र कः दोषः भवति? तथैव विद्या भवति चेत् तस्याः दोषः कः भवति? कुलम् इत्यस्य दोषः कः इति पूर्वं तेन उक्तं। तर्हि वास्तविकी विद्या का इति वक्तव्यं खलु? तथैव वास्तविकं धनं किम् इति वक्तव्यं, वास्तविकं कुलं किम् इति वक्तव्यं। तदिदानीम् एतेन श्लोकेन वदति। दया एव विदिता विद्या। तर्हि मुख्या विद्या, प्रसिद्धा विद्या का इत्युक्ते दया एव। तर्हि धनं किम् इति चेत् सत्यमेव अक्षयं धनम्। तत्र पूर्वं किमुक्तं तेन? धनं मुहूर्तनिधनं भवति इत्युक्ते क्षणकाले नाशं प्राप्नोति धनं। तर्हि तादृशं धनं किमस्ति यत् नाशं न प्राप्नोति इति इदानीं वक्तव्यं। तदेव सः वदति सत्यमेव अक्षयं धनम् इति। नाशरहितं धनं किम् इति चेत् सत्यमेव। अनन्तरम् अकलङ्कविवेकानां शीलमेव अमलं कुलम्। अकलङ्कविवेकानां, कलङ्करहितः विवेकः येषाम् अस्ति ते अकलङ्कविवेकाः। कलङ्करहितम् इत्युक्ते दोषरहितम् इति। कलङ्करहितः विवेकः येषाम् अस्ति ते अकलङ्कविवेकाः। तादृशानां शीलमेव अमलं कुलम्। अमलम् इत्युक्ते निर्मलं, शुद्धं। कुलं भवति शीलमेव। अथवा तत्र अमलं शीलम् इत्यपि वक्तुं शक्यते। अमलं शीलमेव कुलं भवति। वास्तविकं कुलं किम् इत्युक्ते अमलं शीलम् इति। इत्युक्ते शुद्धं शीलम्, अथवा शीलमेव अमलं कुलं। शुद्धं कुलं किम् इति चेत् शीलमेव इति। अन्वयं वयम् उभयथापि कर्तुं शक्नुमः। अमलं कुलं शीलमेव, अथवा अमलं शीलम् एव कुलम् इति कश्चन अल्पः अर्थभेदः अस्ति तावदेव। शुद्धं शीलमेव वास्तविकं कुलम् इति एकः अर्थः। द्वितीयः अर्थः शीलम् एव शुद्धं कुलम्, अन्यत् सर्वमपि कुलम् अशुद्धम् इति। वास्तविकम् इत्युक्ते शुद्धं कुलं वस्तुतः किम् इति चेत् शीलमेव इति। वास्तविकं कुलं किम्, शाश्वतं धनं किम्, उत्तमा विद्या का इति एतेन श्लोकेन वदति। दयैव विदिता विद्या सत्यमेवाक्षयं धनम्, अकलङ्कविवेकानां शीलमेवामलं कुलम्। अनन्तरम् अभोगसुभगा भूतिः
अदैन्यधवलं कुलम् अदर्पविशदा विद्या भवत्युन्नतचेतसाम् अभोगसुभगा भूतिः। भूतिः इति शब्दस्य अत्र धनम् इत्यर्थः। भूतिः इत्यस्य ऐश्वर्यम् इत्यर्थः। अभोगसुभगा भूतिः इत्युक्ते ऐश्वर्यस्य अभोगः। ऐश्वर्यं वस्तुतः भोगार्थमेव अस्ति। अत्र अभोगः इत्युक्ते तत्र अत्यधिकः भोगः यः न क्रियते तादृशेन अभोगेन सुभगा। सुभगा इत्युक्ते श्रेष्ठा उत्तमा इत्यर्थः। एवञ्च अभोगसुभगा भूतिः। अभोगसुभगम् ऐश्वर्यम् अभोगसुभगं धनम् अदैन्यधवलं कुलम्। अत्र सर्वत्रापि समस्तपदेन यत् विशेषणं सः वदति अतीव एकेनैव शब्देन अधिकम् अर्थं यथा वक्तुं शक्येत तथा सः समासं करोति। अत्र पूर्वमपि वयं तत्र पूर्वेषु श्लोकेषु अपि द्रष्टुं शक्नुमः। मुहूर्तनिधनं धनम् इत्यत्रापि तथैव। विनयावनतं शिरः। अत्र सर्वत्रापि शब्दः सरलः अस्ति, अपि च एकेन समस्तपदेन अधिकम् अर्थं सः वक्तुम् इच्छति। अत्रापि पुनः एकैकेन वाक्येन यद् वक्तव्यं तत् केवलं सः एकेन पदेन वदति, अभोगसुभगा भूतिः इति। यदि अन्यभाषया वक्तव्यं तर्हि कदाचित् एकेन वाक्येन वक्तव्यं, किञ्चित् विवरणं तत्र दत्त्वा वक्तव्यं भवति। अत्र तु एतेन समासेन अल्पाक्षरैः वक्तुं शक्यते। अदैन्यधवलं कुलम्। दैन्याभावकारणेन यत् कुलं धवलं भवति इत्युक्ते दैन्यरहितं कुलं। दैन्यराहित्येन धवलं कुलं। धवलम् इत्युक्ते शुभ्रं। तादृशं यत् कुलं भवति। अपि च अदर्पविशदा विद्या। अदर्पकारणेन दर्पाभावकारणेन विशदा विद्या। विशदा इत्युक्ते स्वच्छा इत्यर्थः। एते त्रयः अथवा एते त्रयः इति अत्र पृथक् पृथगन्वयः। अभोगसुभगा भूतिः अधैन्यधवलं कुलम् अदर्पविशदा विद्या भवति उन्नतचेतसाम्। उन्नतचेतसः ये भवन्ति इत्युक्ते येषां चेतांसि उन्नतानि भवन्ति ते उन्नतचेतसः। उन्नतचेतस् इति शब्दः अत्र सकारान्तशब्दः, सकारान्तपुंलिङ्गशब्दः। उन्नतचेताः उन्नतचेतसौ उन्नतचेतसः इति एवं रूपाणि भवन्ति एतस्य। तेषाम् उन्नतचेतसां भूतिः अभोगसुभगा भवति। तेषां कुलम् अदैन्यधवलं भवति। तेषां विद्या अदर्पविशदा भवति। अत्र विशेषणानि यानि उक्तानि अत्र एतानि विशेषणानि अस्माभिरपि प्रयोक्तुं शक्यानि। इत्युक्ते विद्यायाः विषये यदि अस्माभिः वक्तव्यं कस्यचित् कश्चन अस्ति तादृशः यस्य दर्पः नास्ति किन्तु सः विद्यावान्, तस्य विषये वक्तव्यं चेत् तस्य विद्या अदर्पविशदा इत्युक्ते दर्पाभावकारणेन तस्य विद्या अतीव विशदा इत्युक्ते शुभ्रा अस्ति इति, स्वच्छा अस्ति इति। विशदम् इत्युक्ते वस्तुतः क्लियर् इत्यर्थः। इत्युक्ते स्पष्टं स्वच्छं शुभ्रम् इति एतेषु अर्थेषु विशदशब्दस्य प्रयोगः क्रियते। एवञ्च तस्य विद्या तादृशी भवति।
अदर्पविशदा भवति इति। अस्तु, अत्र प्रश्नाः सन्ति चेत् पृच्छन्तु। प्रश्नानन्तरं यदि समयः अस्ति, यदि शक्यते इतोपि पठामः, किन्तु इदानीं यदि प्रश्नाः सन्ति तर्हि कृपया पृच्छन्तु। महोदय, अत्र 31 श्लोके अदैन्य धवलम् इति अस्ति। अदैन्यम् इति युक्ते किमर्थम्? अदैन्य 31 श्लोके खलु, एकक्षणं वदामि। तत्र अदैन्यम् इति शब्दस्य दैन्याभावः इत्यर्थः। दैन्यम् इति शब्दस्य दीनत्वम् अथवा दारिद्र्यं। तत्र दीनत्वं बहुविधं भवितुमर्हति। तत्र वस्तुतः दीनत्वम् इति शब्दस्य अर्थः भवति योग्यतायाः अभावः, सामर्थ्यस्य अभावः। तत् दारिद्र्यकारणेन भवितुमर्हति, शीलं नास्ति इति कारणेन भवितुमर्हति, विद्या नास्ति इति कारणेन भवितुमर्हति। दीनत्वं येन केनापि प्रकारेण भवितुमर्हति। तादृशं किमपि दैन्यं नास्ति इति कारणेन यस्य कुलं धवलं शुभ्रम् अस्ति, अथवा यत् कुलं धवलम् अस्ति, शुभ्रम् अस्ति, तादृशं कुलम् इत्यर्थः। इत्युक्ते तस्मिन् कुले किमपि दैन्यं नास्ति इति। तत्र इदानीं यथा मया उक्तं, येन येन प्रकारेण दैन्यं भवितुमर्हति तादृशं किमपि दैन्यं तस्मिन् कुले नास्ति इति कारणेन तत् कुलं धवलं शुभ्रम् इति। महोदय, लावण्य ललिता कृतिः 21 श्लोकेन अस्ति। लावण्य ललिता कृतिः, तत् समस्तपदस्य विग्रहवाक्यं कृपया वदतु महोदय। लावण्येन ललिता, लावण्य ललिता, लावण्य ललिता आकृतिः यस्याः सा लावण्य ललिता कृतिः। तत्र आकृतिः इति शब्दः। ओके। लावण्यम् इत्युक्ते सौन्दर्यम् इति। सौन्दर्यकारणेन तस्याः आकृतिः ललिता। आकृतिः इत्युक्ते स्वरूपं, लक्षणमासीत्, सुलक्षणमासीत्। आम्, लावण्येन ललिता आकृतिः यस्या, आकृतिः यस्याः सा, यस्याः सा। पुनः अत्र वस्तुतः लावण्यं लालित्यं सर्वं सामान्यतः समानार्थे एव प्रयुज्यते। अत्र लावण्यकारणेन सा द्रष्टुं सम्यक् आसीत् इति, लक्षणा सुलक्षणा आसीत् इति तात्पर्यं तावदेव। 31 श्लोकेन भवत्युन्नतचेतसाम् भवति उन्नतचेतसाम् इति समस्तपदस्य विग्रहवाक्यं। तत्र भवति इति भिन्नं पदम्, उन्नतचेतसाम् इति भिन्नं पदम्। तत्र उन्नतचेतसाम् इत्यस्य उन्नतं चेतः येषां ते
चेतः इत्युक्ते मनः अथवा अन्तरङ्गम् इति वा यस्य मनः अथवा यस्य अन्तरङ्गम् उन्नतं तादृशः एवञ्च उन्नतं चेतः यस्य सः उन्नतचेताः एषः सकारान्तशब्दः चेतः इति सकारान्त नपुंसकलिङ्गशब्दः इदानीं समस्तपदं यदस्ति तत्र बहुव्रीहि समासः अस्ति खलु महोदय चेतः पुनः समस्तपदं पुल्लिङ्ग सकारान्त पुल्लिङ्गं वा नपुंसकलिङ्गं वा चेतस् चेतः इति सकारान्त नपुंसकलिङ्गशब्दः चेतस् इति तत्र प्रातिपदिकं तत् नपुंसकलिङ्गमस्ति किन्तु अत्र समस्तपदं यदस्ति तत् अन्यपदार्थप्रधानं यतोहि बहुव्रीहि समासः इति कारणेन अन्यपदार्थप्रधानः भवति इदानीं पुरुषस्य विशेषणं पुरुषमुद्दिश्य उच्यते इति कारणेन उन्नतचेतस् इति सकारान्त पुंलिङ्गशब्दः सञ्जातः ओके स्त्रियः अपि विशेषणं भवितुमर्हति स्त्री चेदपि उन्नतं चेतः यस्याः सा इत्यर्थेपि उन्नतचेतस् इति सकारान्तशब्दः भवति आं महोदय तदानीं तत्र उन्नतचेताः इति प्रथमविभक्तौ एकवचने भवति ओके तत्र उन्नतचेतः इति न भवति उन्नतचेताः उन्नतचेतसौ उन्नतचेतसः पुंलिङ्गे स्त्रीलिङ्गे च उभयत्रापि ओके आं महोदय चेतसा यस्या सा इति अपि वयं वक्तुं शक्यते वा यदि वयं स्त्रीलिङ्गं उपयुज्य स्त्रीलिङ्गस्य विशेषण स्त्रीलिङ्गपदस्य विशेषणत्वेन वक्तुम् इच्छामः तर्हि उन्नतं चेतः यस्याः सा इत्यपि वक्तुं शक्नुमः ओके आं महोदय यतोहि उन्नतचेतसाम् इति पुंलिङ्गे स्त्रीलिङ्गे च समानं भवति ओके आं महोदय धन्यवादः भगिनी अत्र 27तः 30 पर्यन्तं श्लोकः तु द्रष्टुं न शक्यते राधा भगिनी तत्र स्क्रीन् शेर् मध्ये तु न द्रष्टुं शक्नोमि तत्र भवद्भिः पुस्तकं प्राप्तं खलु एतस्य PDF प्राप्तं खलु सर्वैः तदेव स्थापयन्तु तदानीं एषः क्लेशः न भवति अत्र कदाचित् स्क्रीन् शेर् मध्ये कदाचित् समस्या भवितुमर्हति किन्तु तत्र PDF यदि न प्राप्तं तर्हि प्रेषयामः तदेव स्थापयन्ति चेत् समीचीनम् महोदयः प्रचक्रमे इत्युक्ते आरब्धवान् इति प्रारभते तत्र लिट्लकारे प्रचक्रमे इति लिट्लकाररूपम् इत्युक्ते भूतकाले एकवचनं वा आम् एकवचनम् अस्तु महोदयः प्रचक्रमे प्रचक्रमाते प्रचक्रमिरे इति त्रिषु वचनेषु रूपाणि अस्तु प्रक्रमते इति लट्लकारे अत्र सामान्यतः क्रियापदं यत्किमपि प्राप्तं चेत् तस्य लट्लकाररूपं किम् इत्यपि जानीमः चेत् समीचीनं प्रक्रमते प्रक्रमेते प्रक्रमन्ते अस्तु क्रमे इति लट्लकाररूपाणि एवं भवन्ति धन्यवादः महोदय महोदय अत्र 26तमे श्लोके हस्तावलम्बनम् इति अस्ति विग्रहवाक्ये भवति हस्त अवलम्बनं वा हस्तेन अवलम्बनम् अथवा हस्तस्य अवलम्बनं तत्र तु षष्ठी तत्पुरुषः एव वक्तव्यः हस्तस्य अवलम्बनं हस्तावलम्बनम् इति हस्तेन अवलम्बनम् इत्यपि शक्यते वक्तुं
तृतीय तत्पुरुषः अथवा षष्ठी तत्पुरुषः। अवलम्बनम् इति तस्य अर्थं किं शब्दस्य? सपोर्ट् दानम् इति। अवलम्बनम् महोदय षड्विंशति श्लोकेन मूढानां क्रियते येन क्षणं हस्तावलम्बनम् इत्युक्ते मूढानां दर्प अवलम्बनं नीत्वा भवति इति अर्थं वा? न मूढानां तत्र हस्तावलम्बनम् इत्यस्य तात्पर्यं वस्तुतः हस्तावलम्बनं दत्वा तेषाम् उद्धरणम् इति। इत्युक्ते मूढानां हस्तावलम्बनेन मूढानाम् उद्धारार्थं तादृशः कोऽपि उपायः नास्ति इति। ओके ओके अस्तु इति तात्पर्यं तथा श्लोकस्य। आम् हस्तावलम्बनं वस्तुतः उद्धारार्थं क्रियते। हस्तेन अवलम्बनं दत्वा शक्यते कस्यचित् उद्धारं कर्तुम् इच्छामः, न कर्तुं शक्यते, हस्तावलम्बनेन न कर्तुं शक्यते। इत्युक्ते येन उपायेन वयं मूढानां हस्तावलम्बनं दातुं शक्नुमः तादृशः कोऽपि उपायः नास्ति इति। महोदय अत्र 31 श्लोके अदर्प विशदा विग्रहवाक्य अदर्पेण विशदा एवं भवति वा? सत्यम्, अदर्पेण विशदा। अत्र अभोग सुभग इति वाक्यस्य अर्थं किं भवति? सुभग इति उक्त्वा श्रेष्ठ, अभोग सुभग इति अभोगकारणेन सुभगा इति। तत्र अभोगः इति शब्दस्य स्वयम् एवं तात्पर्यं वयं स्वीकर्तुं शक्नुमः। कस्यचित् समीपे धनमस्ति, तस्य धनस्य उपभोगं सः न कृतवान्, अपि तु तस्य दानं कृतवान् अथवा सत्कार्ये तस्य विनियोगं कृतवान् इति कारणेन तत् धनं सुभगम् इत्युक्ते सार्थकम् अथवा किं वक्तव्यं, श्रेष्ठम् इति वा। इत्युक्ते तस्य धनस्य उपभोगः न कृतः इति कारणेन तत् धनं श्रेष्ठम् अथवा सार्थकम् इति। तर्हि भोगम् अकृत्वा सः अन्यत् किं कृतवान् इति चेत् वयम् अन्यप्रकारेण चिन्तयितुं शक्नुमः। दानं कृतवान् इति वा अथवा सत्कार्ये विनियुक्तवान् इति वा चिन्तयितुं शक्नुमः। तादृशं धनं सुभगं भवति इति। अस्तु,
अन्ये केऽपि प्रश्नाः न सन्ति चेत् वयं समापयितुं शक्नुमः। शिवानी भगिनी समापयामः वा? अस्तु। अस्तु, शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। शुभरात्रिः सर्वेभ्यः। अग्रिमसप्ताहे मिलामः पुनः। शुभरात्रिः। धन्यवादः महोदय। धन्यवादाः। शुभरात्रिः। धन्यवादः। पुनर्मिलामः।